ଜୟ ଜଗନ୍ନାଥ, ଜୟ ଭୋଳାନାଥ, ଜୟ ଭୋଳାନାଥ। ଆସନ୍ତୁ ଭୋଳାନାଥଙ୍କର ମାନସ ପୂଜା ପାଠ କରିବା। ଜୟ ଭୋଳାନାଥ। ରତ୍ୟୈ କଳ୍ପିତମାସनं ହିମଜଳैः ସ୍ନାनं च ଦିବ୍ୟାମ୍ବରं ନାନାରତ୍ନବିଭୂଷିतं ମୃଗମଦାମୋଦାङ्କିतं ଚନ୍ଦनं जातिचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देव दयानिधे पशुपते हृतकल्पितं गुह्यताम्। सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधिभुजुतं रम्भाफलं पानकं शाकानामजुतकन्दं रुचिकरं कर्पूरकण्डुजलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु। छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरी मृदङ्गकाहळ कलागीतं च नृत्यं तथा साष्टाङ्गप्रणतिस्तुति बहुर्विधा ह्यतत समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजा गृहाण प्रभो। आत्मा त्वं गिरिजां मतिः सहचरा प्राणा शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधिः स्तोत्राणि सर्वागिरो यद् कर्म करोमि तत् दक्षिणं समो तवाराधनं करचरणं कृतं वाक्कायं कर्मजं वा श्रवणं नयनजलं नयनजं वा मानसं वा अपराधं विहितम् अभिहितं वा सर्वं एतत् क्षमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। श्री शंकराचार्य विरचित मानस पूजा पूजन संपूर्णम। जय जगन्नाथ, जय भोलानाथ, जय जगन्नाथ, जय भोलानाथ।